ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवदवर्णनम्। हिरण्याक्षं तावत् वरदभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्गापरिमिते भवद्भक्तः गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्रापत् धरणिधरम् उद्यन्तमुदकात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतम् अवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावादाय प्रसभमुदयुङ्क्ता मृदविधौ गदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्गे द्रुतममुं निरुन्द्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायां दितिभुवः गदाघातात् भूमौ झटिति पतितायाम् अहह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि ददानोरुरुचिषे ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्दत्येनत् करकलितचक्रप्रहरणात् समारुष्टः मुष्ट्या स खलु वितुदं स्वां समतनूत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्गणलवणिपातेन विदुते ततो मायाचक्रे विततघनरोषान्दमनसं गरिष्ठाभिमुष्टिप्रहृतिभिः अभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायसोऽयं तव करसरोजप्रमथितः गलद्रक्तो वक्त्रात् अपतत् ऋषिभिः श्लाघितहतिः तदा त्वाम् उद्धाम प्रमदबरविद्योतिहृदयाः मुनीन्द्रा सान्द्राभिः स्तुतिभिः अनवन् अध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणः चक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशे अप्युपसदः मुनीन्द्रै इत्यादिस्तवनमुखरैः मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्द्यारोगं मे सकलमपि वातालयपते। अत श्रीमन्नारायणीये त्रयोदशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।